नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। माया कल्पित मात्रता मुखमृषाद्वैत प्रपंचाश्रयः सत्यज्ञान सुखात्मक श्रुतिशिखोत्थाखण्डधी गोचरः मिथ्याबन्ध विधूननेन परमानन्दैकतानात्मकं मोक्षं प्राप्तैव स्वयं विजयते विष्णुर्विकल्पोचितः। प्रथमं मिथ्यात्वलक्षणं विचार्यमाणमस्ति। सदसद्विलक्षणत्वम् इत्यस्य कोऽर्थः इति पृष्ट्वा त्रेधा विकल्पं कृत्वा तत्र आद्यं विकल्पं परित्यज्य द्वितीयं तृतीयं च स्वीक्रियते इति सिद्धान्तिना उक्तम्। तथा च इदानीं सदसद्विलक्षणत्वं नाम सत्वात्यन्ताभाव असत्वात्यन्ताभावरूपधर्मद्वयवत्वम् इति स्वरूपमुक्तम्। तत्रापि अस्मिन् मिथ्यात्वस्वरूपे लक्षणे सत्वम् इति प्रविष्टम्, असत्वम् इति प्रविष्टम्। इदं च सत्वम् असत्वं किं रूपम् इति विचारणीयम्। तदा तयोः किं परस्परविरहरूपत्वमस्ति वा अथवा परस्परविरहव्यापकत्वमस्ति वा अथवा परस्परविरहव्याप्यत्वमस्ति वा इति विचारितम्। परस्परविरहरूपत्वं नाम एकम् अपरस्य अभावरूपम् इत्यर्थः। परस्परविरहव्यापकत्वं नाम एकम् अपरस्य अभावरूपमिति न, परन्तु एकस्य अभावः यत्र अस्ति तत्र अपरम् एवं रीत्या परस्परविरहव्यापकत्वम्। तत्सर्वं परीक्षितम्। तत्र परस्परविरहरूपत्वं नाम किम् इति उदाहरणं च उक्तम्। घटः घटाभावः। लोके घटस्य अभावः घटाभावः, घटाभावस्य अभावः घटः। तथा च अनयोः परस्परविरहरूपत्वम्। परस्परविरहव्यापकत्वम् इति कुत्र दृष्टम् इति किमपि उदाहरणं वक्तव्यम्। इदं वक्तुं शक्यते। घटत्वं घटभिन्नत्वम् इति धर्मद्वयम्। घटत्वं घटभिन्नत्वम्। अत्र पश्यन्तु, यत्र यत्र घटत्वाभावः पटे तत्र घटभिन्नत्वमस्ति। यत्र यत्र घटभिन्नत्वाभावः घटे, घटभिन्नत्वाभावः घटे खलु अस्ति, तत्र घटत्वमस्ति। एवञ्च यत्र घटत्वाभावः तत्र घटभिन्नत्वं, यत्र यत्र घटभिन्नत्वाभावः तत्र घटत्वम् इत्यस्ति। तस्माद् अनयोर्धर्मयोः
परस्पर विरह व्यापकत्वम् उदाहर्तुं शक्यते। परस्पर विरह रूपत्वं नास्ति। यतोहि परस्पर विरह रूपत्वं नाम कथं भवेत्? घटत्वस्यैव अभावः घटभिन्नत्वं, तथा नास्ति। घटत्वस्य अभावो नाम घटत्वाभावः तावदेव। घटभिन्नत्वं नाम अन्यः पदार्थः, घटभेदः, अन्योन्याभावः सः। एवञ्च अनयोः परस्पर विरह रूपत्वं तु नास्ति इति एकम् उदाहरणं मनसि धर्तुं शक्यते। एवमेव परस्पर विरह व्याप्यत्वं तत् कुत्र दृष्टम् इत्युक्ते गोत्व अश्वत्वयोः, ग्रन्थकारेणैव उदाहृतं। गोत्व अश्वत्वयोः परस्पर विरह व्याप्यत्वम्। एवञ्च लोके एतत् सर्वं दृष्टं। तत्र सत्त्वासत्वयोः किम् एतेषु कीदृशं स्वरूपं स्वीकर्तव्यम् इति पृष्टे तत्र परस्पर विरह रूपत्वं वा परस्पर विरह व्यापकत्वं वा नास्ति, किन्तु परस्पर विरह व्याप्यत्वं वर्तते इति प्रथमतः परीक्ष्य निर्णीतम्। तेन च निर्णयेन किं लब्धं? व्याघातः परिहर्तुं शक्यते इति लब्धम्। कथम् इत्युक्ते परस्पर विरह रूपयोर्द्वयोर्धर्मयोः अभावौ न समानाधिकरणौ इति कृत्वा तौ एकत्र यदि साध्येते तर्हि अवश्यं व्याघातः स्यात्। एवमेव परस्पर विरह व्यापकयोर्द्वयोर्धर्मयोः अभावौ एकत्र साध्येते चेदपि व्याघातः स्यात्। परन्तु एतद्वयं सत्त्वासत्वयोर्नास्ति। किं तर्हि अस्ति? परस्पर विरह व्याप्यत्वमस्ति। परन्तु परस्पर विरह व्याप्ययोर्द्वयोर्धर्मयोः अभावौ एकत्र भवितुमर्हतः। तस्मात् तयोः एकत्र साधने व्याघातदोषः प्रष्टुं न शक्यते इति ग्रन्थः परिसमापितः। एवञ्च सत्त्व असत्त्वयोः साध्ये प्रवेशनीययोः साध्यस्वरूपघटकयोः स्वरूपं निर्वक्तव्यं। तच्च अस्माभिः इत्थं निरुच्यते यथा तयोः परस्पर विरह रूपत्वं वा परस्पर विरह व्यापकत्वं वा नास्ति, तथा तस्य स्वरूपं निर्वक्तव्यम्। निरुच्यते च। किं निरुक्तं? सत्वं नाम कालत्रय अबाध्यत्वम्, असत्वं नाम क्वचिदप्युपाधौ सत्वेन प्रतीत्यनर्हत्वम्। एवं रूपेण निर्वचनं कृतम्। इदं च निर्वचनम् इदानीं किञ्चित् परीक्षणीयमस्ति। लक्षणं सत्वम् इति तु कुत्र अपेक्षते? ब्रह्मण्येव। ब्रह्मण्येव विद्यमानं सत्वम् अत्र सत्वम् इत्यनेन उच्यते। तस्य किं स्वरूपं? कालत्रय अबाध्यत्वम् इति। केवलम् अबाध्यत्वम् इत्येव उच्यताम् इति चेत् न। शुक्तिरूप्यस्यापि प्रतीतिकाले अबाध्यत्वमस्ति, वियदादिप्रपञ्चस्यापि ब्रह्मज्ञानपर्यन्त अबाध्यत्वमस्ति इति कृत्वा उभयत्रापि प्रातिभासिके व्यावहारिके च अतिव्याप्तिः स्यात्। तस्मात् किमुक्तं? कालत्रय अबाध्यत्वम् इत्युक्तम्। किं नाम कालत्रयाबाध्यत्वं? त्रैकालिकाबाध्यत्वं। कालत्रयाबाध्यत्वम् इत्युक्ते कालत्रयेपि यत् न बाध्यते तत् कालत्रयाबाध्यम् इति सामान्यतः अर्थः। किं कालत्रयं? भूतकालः, वर्तमानकालः, भाविकालः। यद्येवम् उच्यते तर्हि दोषो भवति। कुतः? कश्चित् घटः ह्यः आसीत्, अद्य अस्ति, श्वोऽपि भविष्यति, तर्हि कालत्रये सः अबाध्यः इति कृत्वा कालत्रय अबाध्यत्वं घटेप्यागतम् इति कश्चित् पृच्छेत्। अतः कालत्रयाबाध्यत्वम् इत्यस्यापि यथाश्रुतार्थो न, किन्तु कालानवच्छिन्नम् अबाध्यत्वम् इत्यर्थः।
कालेन अनवच्छिन्नम् अबाध्यत्वं कालत्रयाबाध्यत्वम् इति अभिप्रायः। एवञ्च कालानवच्छिन्नम् अबाध्यत्वं सत्वम् इति सत्वस्वरूपं स्थितं। ब्रह्मणि इदं सत्वम् अस्ति। एवमेव असत्वस्य यत् स्वरूपं निरुक्तं तदपि परीक्षणीयम्। किं तदुक्तं ग्रन्थकारेण? क्वचिदप्युपाधौ सत्त्वेन प्रतीत्यनर्हत्वम् असत्वम् इति। प्रतीत्यनर्हत्वम् इत्येव उच्यताम्। एतावत् दूरं किमर्थम् इति विचारणीयं खलु। प्रतीत्यनर्हत्वम् इति चेत् न। असत्वम् इत्यस्य लक्षणं स्वरूपं कुत्र योजनीयमस्ति? शशशृङ्गादौ। शशशृङ्गादौ लक्षणसमन्वयः कर्तव्यः। अप्रतीयमानत्वम् असत्वम् इति उच्यते चेत् लक्षणसमन्वयो न भवति। यतोहि शशशृङ्गम् इति शब्दं श्रुत्वा कश्चित् अर्थः प्रतीयते खलु। सः लोके अस्ति न वा सः अन्यो विषयः। प्रतीतिस्तु भवति, काचन प्रतीतिर्भवति, न भवति इति न वक्तुं शक्यते। प्रतीतिः अनुभवसिद्धा। शशशृङ्गम् इत्युक्ते प्रतीतिः अनुभवसिद्धा। अतः प्रतीयमानत्वं तस्याप्यस्ति। तस्मात् किं कुर्मः? सत्त्वेन प्रतीत्यनर्हत्वं, सत्त्वेन अप्रतीयमानत्वं, सत्त्वेन अप्रतीयमानत्वम् इति वक्तव्यम्। सत्त्वेन इति तृतीयायाः प्रकारता निरूपकत्वम् अर्थः। एवञ्च सत्त्वप्रकारकप्रतीति अविषयत्वं, सत्त्वप्रकारकप्रतीत्यविषयत्वम् इति वक्तव्यम्। तर्हि सम्यक् जातं वा? सम्यक् जातं। यतोहि असद् अस्ति अथवा शशशृङ्गम् अस्ति इति न प्रतीयते। शशशृङ्गम् इति प्रतीयते तावदेव, शशशृङ्गम् अस्ति इति न प्रतीयते। तस्मात् सत्त्वप्रकारकप्रतीति अविषयत्वं तत्र अस्ति। अन्यत् सर्वम् अस्ति इति प्रतीयते। शुक्तौ रूप्यभ्रमकालेपि रूप्यम् अस्ति इति प्रतीयते। शशशृङ्गं तु अस्ति इति न प्रतीयते। तस्मात् सत्त्वप्रकारकप्रतीत्यविषयत्वं तत्र अस्ति। अतः लक्षणसमन्वयः इति। परन्तु न सम्यक्। यतोहि अहं वदामि शशशृङ्गमस्ति इति वदामि। इदानीं कः शाब्दबोधो जातः? शशशृङ्गमस्ति इति वाक्यात् कश्चित् बोधो जायते खलु। न योग्यता नास्ति इति कृत्वा बोधः एव न जायते इति यदि उच्यते तर्हि शशशृङ्गम् इति शब्दं श्रुत्वापि कोऽपि बोधो न जायते इति वक्तव्यम्। यतः शशीयं शृङ्गम् इति तु अयोग्यम्। यदि बोधो न जायते तत्रापि बोधो न जायते इति वक्तव्यम्। तत्र यदि जायते तर्हि अत्रापि जायते। जायते इति वक्तुं युक्तम्। यतोहि अत्यन्तासत्यपि ह्यर्थे ज्ञानं शब्दः करोति हि इति अस्ति। अर्थः अत्यन्तम् असन् भवतु, शब्दप्रयोगे कृते कश्चित् बोधस्तु भवत्येव। सः प्रमा इति नोच्यते, बोधो भवति कश्चित् इति स्थितिः। सा विकल्पवृत्तिः इति कैश्चित् उच्यते। योगशास्त्रे विकल्पवृत्तिः इत्युच्यते। सा अत्रापि स्वीक्रियते। कश्चित् बोधो जायते इति तु अङ्गीकर्तव्यम्। सः बोधः कीदृशः इति अनन्तरं परीक्षिताम्। तद्विषये परीक्षा अस्ति। तत्र धीरूपा वृत्तिर्वा अन्या वृत्तिर्वा कीदृशं तत् ज्ञानम् इत्यादिकं चिन्तनीयं भवतु नाम। परन्तु कश्चित् बोधो जायते तर्हि असत् शशशृङ्गं सत् अथवा शशशृङ्गम् अस्ति इत्यादि वाक्यात् जायमानो यो बोधः सत्त्वप्रकारकबोधः, सत्त्वप्रकारकशशशृङ्गविशेष्यकबोधः, तद्विषयत्वं शशशृङ्गे अस्ति। तर्हि सत्त्वप्रकारकप्रतीति विषयत्वमेव तत्र आगतं, न तु अविषयत्वम् इति क्लेशः। तर्हि किं कुर्मः?
सत्वप्रकारक प्रत्यक्ष प्रतीत्य विषयत्वम् इति स्वीकुर्मः। इदानीं षष्ठशृङ्गादि विषये कदाचित् सत्वप्रकारक शाब्दबोधात्मक प्रतीति विषयत्वं स्यात्, तथापि प्रत्यक्ष प्रतीतिर्जायते वा इन्द्रियेण षष्ठशृङ्गमस्ति इत्येवं ज्ञानं न भवति। कदाचित् भ्रमो भवति कस्यचित् मन्यतां, भ्रमे विषयीभूतं चेत् तत् प्रातिभासिकमेव। भ्रमात्मक प्रत्यक्ष प्रतीति स्यात्, न वारयितुं शक्यते। यतोहि शशशृङ्गम् इति बहुवारं श्रुत्वा कश्चित् काननं गतः, तत्र किमपि दृष्ट्वा कञ्चन जन्तुविशेषं दृष्ट्वा, शृङ्गवत् जन्तुविशेषं दृष्ट्वा इदमेव शशशृङ्गम् इति कस्यचित् भ्रमः स्यात्, शशस्यापि शृङ्गमस्ति इति। यदि भ्रमो भवति तर्हि तत्र भ्रमे विषयीभूतं तु प्रातिभासिकमेव। तस्मात् भ्रमविषयत्वम् आलोच्य न वक्तव्यम्। अपि च भ्रमश्चेत् सः चक्षुरिन्द्रियजन्यज्ञानं न भवति। चक्षुरिन्द्रियस्य तत्र प्रातिभासिकग्रहणाय उपयोगो नास्ति, साक्षिवेद्यत्वं तस्य वक्तव्यम् अस्मदीय प्रक्रियानुसारम्। एवं चेत् सत्वप्रकारक प्रत्यक्ष प्रतीत्य विषयत्वम् इति वक्तुं शक्यते। सत्वप्रकारक प्रत्यक्ष प्रतीतिर्न भवति, इदमेव असत्वम् इति कथयामो वा इति चेत् तदपि न। केचन पदार्थाः अतीन्द्रियाः वर्तन्ते। यथा इदानीं गुरुत्वं स्वीक्रियतां। गुरुत्वम् इति कश्चन गुणः तार्किकैः उच्यते। गुरुत्वम् अतीन्द्रियो गुणः। तर्हि गुरुत्वं सत् इति प्रत्यक्षप्रतीतिर्न भवति इति कृत्वा गुरुत्वेपि असत्वं स्यात्। सत्वप्रकारक प्रत्यक्षप्रतीति अविषयत्वात् गुरुत्वेपि असत्वं स्यात्। तदा उच्यते प्रत्यक्षप्रतीतिः इति मास्तु, एवञ्च प्रत्यक्षप्रतीति अविषयत्वम् इति प्रत्यक्षत्वं घटयित्वा लक्षणं न वक्तव्यम्। तस्मात् ग्रन्थकारेण किं कृतं, क्वचिदप्युपाधौ सत्त्वेन प्रतीत्यनर्हत्वं प्रतीत्यविषयत्वम् इति कृतं। क्वचिदप्युपाधौ सत्त्वेन प्रतीत्यविषयत्वं। तस्य अभिप्रायः कः, यदा गुरुत्वं प्रतीयते, गुरुत्वं यदा प्रतीयते तदानीं प्रत्यक्षप्रतीतिरपि कदाचित् भवितुमर्हति। कथम् इत्युक्ते गुरुत्वं सत् इति यद्यपि न भवति, तथापि घटो गुरुः इति भवति। घटाद्यवच्छेदेन गुरुत्वप्रतीतिर्भवति। घटगुरुत्वं सत्। तत्र सत् इति विशिष्य न वक्तव्यं। सर्वस्मिन्नपि ज्ञाने सत्त्वं प्रकार एव। तस्य उल्लेखो नास्ति चेदपि सत् सत् इत्येव भासते। तत् न वक्तव्यं तावदेव। यद्यत् दृश्यते तत् सदित्येव दृश्यते। तस्मात् सत्त्वं तत्र नियमेन प्रकारः इति स्वीक्रियते। सत्त्वप्रकारक प्रतीतिरेव सर्वापि प्रतीतिः। सर्वापि प्रतीतिः इत्युक्ते प्रातिभासिक व्यावहारिक पारमार्थिक पदार्थ प्रतीतिः सत्त्वप्रकारक प्रतीतिः इति वक्तुं शक्यते। केवलं ब्रह्मज्ञानं सत्त्वप्रकारकं न भवति, निर्विकल्पकम् इति स्थितिः। अन्यत् सर्वं सत्त्वप्रकारक प्रतीतिरेव। सामान्यतः प्रतीतयः तथैव भवन्ति। एवञ्च क्वचिदप्युपाधौ सत्त्वेन प्रतीत्यनर्हत्वम् असत्त्वम्। तस्य कोऽर्थः, उपाधिगतं सत्त्वमादाय प्रतीतिविषयत्वम् इदं बहुत्र अस्ति। इदानीं शुक्तौ रूप्यं यदा पश्यामः भ्रमकाले, तदानीम् उपाधौ विद्यमानं सत्त्वं रूप्ये भासते। उपाधौ इत्युक्ते तत्र किञ्चित् तत् वस्तुगत्या तत्र विद्यमानपदार्थः उपाधिशब्देन ग्राह्यः। इदं पदार्थः वर्तते। इदं पदार्थे विद्यमानं सत्त्वं रूप्ये भासते। एवञ्च उपाधिगतं सत्त्वम् अन्यत्र विद्यमानं सत्त्वमिति तावदेव तात्पर्यम्। अन्यत्र विद्यमानं सत्त्वं रूप्ये भासते। घटो गुरुः इत्यादि स्थलेपि इदं प्रत्यक्षज्ञानमिति वक्तव्यं। गुरुत्वांशे
नैयायिकैः ज्ञानलक्षणा प्रत्यासत्तिः उच्यते। यतः नैयायिकानां कृते खलु इदं परिष्कृतं, तस्मात् तथा वक्तुं शक्यते। तैः तत्र ज्ञानलक्षणा प्रत्यासत्या गुरुत्वं भासते इति वक्तव्यं। गुरुत्वे यत् सत्त्वं तद् अतिरिक्तम् इति नापेक्षते। घटावच्छिन्नचैतन्ये यत् सत्त्वं तदेव गुरुत्वे भासते। घटावच्छिन्नचैतन्ये एव गुरुत्वस्यापि अध्यासात् इत्यादि स्वकीयप्रक्रियानुसारेण अस्माभिः वक्तव्यं। तत्र मया बहु विवरणं न क्रियते, तत्र किञ्चित् प्रक्रियायां गन्तव्यं भवतु। सामान्यरीत्या यदा पश्यामः, उपाधौ विद्यमानं सत्त्वम् आदाय वा सर्वत्र सत्त्वप्रकारकप्रतीतिः उपपादयितुं शक्यते। परन्तु शशशृङ्गे उपाधौ विद्यमानं किमपि सत्त्वं तत्र भासते इति नास्ति। तर्हि इदं प्रष्टुं शक्यते, घटादिपदार्थानां सत्त्वप्रतीतिः कथं? घटादिपदार्थेषु घटादिपदार्थाः स्वावच्छिन्नचैतन्ये अध्यस्ताः। सर्वम् अद्वैतिनां प्रक्रियाम् आदाय एव आलोचनीयं। ये प्रक्रियां न जानन्ति तैः मया किमुच्यते इति न अवगन्तुं शक्यते। अतः प्रक्रियां ये जानन्ति तान् प्रति वदामि। घटस्तु स्वावच्छिन्नचैतन्ये अध्यस्तः। तर्हि घटे भासमानं सत्त्वं स्वावच्छिन्नचैतन्यगतमेव सत्त्वं, न तु अन्यत्र उपाधौ विद्यमानं सत्त्वं। तर्हि कथम् इत्युक्ते, तत्र किं कुर्मः? उपाधिशब्देन स्वापेक्षया अन्यत् सर्वम् उपाधिः इति स्वीकुर्मः। एवञ्च घटापेक्षया अन्यत् सर्वम् उपाधिः, घटापेक्षया अन्यत् सर्वम् उपाधिः इति स्वीकर्तुं शक्यते। तर्हि घटापेक्षया अन्यत् भवति स्वावच्छिन्नचैतन्यं, तद्गतं सत्त्वं घटे भासते। रूप्यादौ शुक्तिरूप्यस्थले इदं पदार्थ गतं सत्त्वम् अथवा तदधिष्ठानगतं सत्त्वं रूप्ये भासते। तादृश सत्त्वप्रकारकप्रतीतिविषयत्वमेव तत्र अस्ति। तर्हि ब्रह्मणि सत्त्वप्रकारकप्रतीतिः कथम् इत्युक्ते, अन्यत्र विद्यमानसत्त्वप्रकारकप्रतीतिर्नास्ति खलु इति क्लेशो भवति। यतः उपाधौ विद्यमानं यत् सत्त्वं तत्प्रकारकप्रतीतिविषयत्वाभावः इति खलु असत्त्वस्य लक्षणमुक्तं। तर्हि ब्रह्मणि अतिव्याप्तिः। ब्रह्मणि ब्रह्म सदिति भासते। तत्र सत्त्वप्रकारकप्रतीतिः ब्रह्म भिन्ने विद्यमानस्य कस्यचित् सत्त्वस्य प्रतीतिर्वा? नास्ति। स्वस्वरूपभूतसत्त्वस्यैव प्रतीतिः इति कृत्वा उपाधौ विद्यमानसत्त्वस्य प्रकारतया प्रतीतिमादाय ब्रह्मणि सत्त्वप्रकारकप्रतीतिविषयत्वं न वक्तुं शक्यते इति कृत्वा प्रतीत्यविषयत्वं ब्रह्मणि आगतम् इति ब्रह्मणि अतिव्याप्तिः स्यात्। सत्त्वप्रकारकप्रतीतिविषयत्वं निर्गुणेऽप्यस्ति। यद्यपि वस्तुतो निर्गुणमपि तत् सत्त्वप्रकारेण प्रतीयते इति तावदेव। सत्त्वप्रकारेण प्रतीयते। निर्गुणत्वं नाम किम्? निर्गुणस्य प्रतीतिविषयत्वं नास्ति इत्यादिकं न। निर्गुणं नाम एतावदेव अभिमतं, स्वसमसत्ताकधर्मशून्यं। स्वसमसत्ताकधर्मशून्यं शून्यत्वं निर्गुणत्वं तावदेव। अन्यत्र सर्वत्रापि समसत्ताकधर्माः सन्ति। घटादिषु पदार्थेषु व्यावहारिकाः धर्माः सन्ति। घटोपि व्यावहारिकः, तत्र विद्यमानाः धर्माः अपि व्यावहारिकाः भवन्ति। कदाचित् प्रातिभासिकाः अपि भवन्ति। भवन्तु, समसत्ताकधर्माः भवन्ति किल। प्रातिभासिक रूप्यादौ अपि समसत्ताकधर्माः भवन्ति। एवञ्च सर्वत्र समसत्ताकधर्मवत्वमेव अस्ति। ब्रह्मणि तु ब्रह्मण्यपि धर्माः भवन्ति, परन्तु व्यावहारिकाः वा प्रातिभासिकाः वा। यदा ब्रह्मणः क्षणिकत्वेन भ्रमो भवति, ब्रह्म क्षणिकम् इति भवति। इदं क्षणिकत्वं प्रातिभासिकं, तस्मात् प्रातिभासिकं क्षणिकत्वं ब्रह्मणि अस्ति। ब्रह्म जगत्कारणम् इति प्रतीतिर्भवति उपनिषद्वाक्येभ्यः। इदं जगत्कारणत्वं व्यावहारिको धर्मः, श्रुत्या उपदिष्टं खलु, तस्मात् व्यावहारिको धर्मः। पारमार्थिकः कश्चित् धर्मः अस्ति इत्यत्र प्रमाणमस्ति वा? नास्ति। तस्मात्
स्वसमसत्ताकधर्मस्तु ब्रह्मणि नास्ति इत्येतावता निर्गुणत्वे क्षतिर्नास्ति। एवञ्च निर्गुणस्यापि सत्त्वप्रकारकप्रतीतिविषयत्वे क्लेशो नास्ति इत्येतत् सर्वं जातम्। परन्तु एतावता असत्त्वस्य निर्वचनं किम् इत्यत्र स्फुटता न जाता। तस्मात् किं कुर्मः, सर्वमेतत् परित्यज्य अस्य संक्षिप्तं रूपम् उच्यते सत्तादात्म्यशून्यत्वम्। सत्तादात्म्यशून्यत्वम् असत्त्वं तावदेव। कथम् एतादृशलक्षणम् आगतम् इत्युक्ते पश्यन्तु, अन्ततो गत्वा युष्माभिः क्वचिदप्युपाधौ इति क्वचिदप्युपाधौ इति इदानीं निवेशनस्य न अतीव प्रयोजनमस्ति इति जातम्। यद्यपि मूलकारेण तथा उक्तं, परन्तु तस्य आपाततः एव प्रयोजनमस्ति। वस्तुतो विचार्यमाणे तस्य निवेशनस्य तथा प्रयोजनं किमपि नास्ति। अतः तत्सर्वं तात्पर्यकथनम् इत्येव आगतम्। तर्हि सत्त्वप्रकारकप्रतीत्यविषयत्वम् इत्येव अस्तु अन्ततो गत्वा इति स्वीकुर्मश्चेत् अन्यत्र क्लेशाः भवन्ति इत्यपि उक्तम्। अयमपि अस्ति अन्यः क्लेशः। सत्त्वप्रकारकप्रतीत्यविषयत्वं नाम सत्त्वप्रकारकप्रतीतिविषयत्वाभावः इति वक्तव्यम्। तर्हि घटादौ अपि तदा तदा सत्त्वप्रकारकप्रतीतिविषयत्वाभावः भवति। कथम् इत्युक्ते प्रतीतिविषयत्वं कदा घटे अस्ति? यदा प्रतीतिरस्ति तदा खलु। यदा कञ्चन घटं कोऽपि न पश्यति, कोऽपि घटं न पश्यति, तस्यां दशायां तस्मिन् घटे सत्त्वप्रकारकप्रतीतिविषयत्वम् अस्ति वा? यतः प्रतीतिरस्ति चेदेव खलु प्रतीतिनिरूपितं विषयत्वं घटे भवति। तस्मात् प्रतीतिविषयत्वमेव, यदा प्रतीतिरेव नास्ति तदा प्रतीतिविषयत्वं घटे नास्ति इति कृत्वा सत्त्वप्रकारकप्रतीत्यविषयत्वं तात्कालिकं घटे अस्ति इति कृत्वा घटस्यापि घटे अतिव्याप्तिः, असत्त्वलक्षणस्य घटे अतिव्याप्तिः। अतः किं कर्तव्यं? प्रतीतिविषयत्वयोग्यत्वम् इति योग्यत्वपर्यन्तम् अनुधावनं कर्तव्यम्। यदा तु प्रत्यक्षप्रतीतिर्नास्ति तदानीमपि प्रत्यक्षप्रतीतिविषयत्वयोग्यत्वमस्ति इति तु अवश्यं परिष्कर्तव्यमेव। तदेव ग्रन्थकारेण उक्तं क्वचिदप्युपाधौ सत्त्वेन प्रतीत्यनर्हत्वम् इति। अनर्हत्वं नाम अर्हत्वाभावः, प्रतीतिविषयत्वयोग्यत्वाभावः इति। परन्तु इदं लक्षणं यदा वक्तव्यं तदा योग्यत्वघटितं लक्षणम् इदं जातं। योग्यत्वघटितं लक्षणं यदा उच्यते तदा अस्माकं कश्चन भारः अस्ति। योग्यतावच्छेदकधर्मः कः इति वक्तव्यं। योग्यत्वपर्यन्तं परिष्कारं कृत्वा अनुधावनं कृत्वा यदा किमपि लक्षणं शास्त्रे उच्यते तदा योग्यतावच्छेदकधर्मो वक्तव्यः। किं तत् इत्युक्ते सत्तादात्म्यं, सत्तादात्म्यवत्वं। सत्तादात्म्यवत्वं नाम सत्तादात्म्यमेव। सत्तादात्म्यं यस्य अस्ति तत् सत्त्वप्रकारकप्रतीतिविषयत्वयोग्यं भवति। यत्र सत्तादात्म्यं नास्ति तत् सत्त्वप्रकारकप्रतीतिविषयत्वयोग्यं न भवति इति व्यवस्था कर्तुं शक्यते। इदञ्च सत्तादात्म्यं स्वमतपरमतसाधारणं निवेश्यते। यतः तथैव निवेशनीयं साध्यस्वरूपे। स्वमतपरमतसाधारणमेव निवेशनीयं। तद्भवति वा इत्युक्ते भवति। परमते, परमते नाम जगत् सत्यत्ववादिनां मते सर्वत्रापि यद्यद् भासते तैरपि सत्त्वेन भासते इति तु स्वीकर्तव्यं। तर्हि सत्तादात्म्यं तु ते अङ्गीकुर्वन्ति। वास्तविकं सत्तादात्म्यं माध्वाः अङ्गीकुर्वन्ति। वस्तुतः घटपटादयः पदार्थाः सन्तः एव सत्स्वरूपाः इति तेषां मतं। तस्मात् वस्तुतः सत्त्वं ते स्वीकुर्वन्ति पदार्थानाम् इति कृत्वा सत्तादात्म्यं सर्वेषु पदार्थेषु वर्तते। अस्माकं रीत्या तु सत्तादात्म्यं वस्तुतो नास्ति, परन्तु सद्रूपे ब्रह्मणि अध्यस्तत्वात् सत्तादात्म्यं भवति, आरोपितं सत्तादात्म्यं भवति। कुत्र? घटपटादि प्रपञ्चे, व्यावहारिक प्रपञ्चे, प्रातिभासिके शुक्तिरूप्यादौ च। ब्रह्मणि सत्तादात्म्यमस्ति वा? नास्ति।
कुतः ब्रह्म स्वयं सद्रूपम् तस्मात् सत् तादात्म्यं ब्रह्मणि नास्ति यतोहि तादात्म्यं नाम इदानीं भेदाभेदघटितः सम्बन्धः तस्मात् ब्रह्मणि सत्तादात्म्यं नास्ति ब्रह्मण स्वयं सद्रूपत्वात् सत्तादात्म्यकृतः सत्त्वप्रकारकप्रतीतिः ब्रह्मणि न किन्तु सद्रूपत्वकृता सत्त्वप्रकारकप्रतीतिः ब्रह्मणि वक्तव्या शुक्तिरूप्यादौ तु सत्तादात्म्यमस्ति घटपटादिप्रपञ्चे च सत्तादात्म्यमस्ति शशशृङ्गे सत्तादात्म्यं नास्ति इति शशशृङ्गे सत्तादात्म्यं नास्ति यद्यपि शशशृङ्गम् अस्ति इति शब्दप्रयोगः क्रियते तर्हि सत्त्वप्रकारकप्रतीतिर्भवति तदर्थं सत्तादात्म्यं शशशृङ्गस्य न वक्तव्यम् यतोहि सन् इति शब्दप्रयुक्तः खलु भवतः तादृश शब्दमहिम्ना तथा प्रतीतिर्जायते न तु सत्तादात्म्यवशात् तर्हि सत्तादात्म्यवशात् सत्त्वप्रकारकप्रतीतिः कुत्र वक्तव्या इत्युक्ते प्रत्यक्षस्थले एव वक्तव्या न अन्यत्र प्रात्यक्षिकी सत्त्वप्रकारकप्रतीतिस्तु शशशृङ्गादौ नास्ति तस्मात् शशशृङ्गादौ सत्तादात्म्यं न अङ्गीक्रियते इति अङ्गीक्रियताम् इति न प्रष्टुं शक्यते यतोहि किमर्थम् अङ्गीकर्तव्यं निमित्तानुसारेण प्रतीतिः इति न प्रतीत्यनुसारेण निमित्तं कल्प्यते प्रतीतिरस्ति चेत् प्रतीतेर्निमित्तं कल्पनीयम् यदि प्रतीतिर्नास्ति तर्हि निमित्तं न कल्पनीयम् इति शास्त्रे सर्वत्र सम्प्रदायः न हि प्रतीत्यस्ति न हि निमित्तमस्ति इत्यारोपः किन्तु आरोपे सति निमित्तानुसरणम् इत्युक्तं परिभाषायाम् अतः शशशृङ्गादौ सत्तादात्म्यं नास्ति सत्पदार्थे तादात्म्येन अध्यस्तत्वाद्वा स्वरूपेण सत्त्वाद्वा सत्तादात्म्यं नास्ति उभयथापि नास्ति इति कृत्वा सत्तादात्म्यशून्यत्वम् असत्त्वम् सत्तादात्म्यशून्यत्वम् असत्त्वम् इति इदमेव लक्षणमस्तु अन्यत् सर्वं मास्तु इत्येव परित्यज्य क्वचिदप्युपाधौ सत्त्वेन प्रतीत्यनर्हत्वम् असत्त्वम् इति दीर्घवाक्यस्य यथाश्रुतार्थं परित्यज्य ततः लभ्यं लक्षणं किम् इति पृष्टे सत्तादात्म्यशून्यत्वम् इति पर्यवसानं कृतम् इदमेकम् असत्त्वस्वरूपं सत्तादात्म्यशून्यत्वम् असत्त्वम् अत्यन्तं सरलम् अन्यान्यपि असत्त्वलक्षणानि भवन्ति तत्र तत्र निरूप्यते कालसम्बन्धित्वाभावः असत्त्वम् इत्यस्ति शक्त्याख्यवृत्त्यविषयत्वम् असत्त्वम् इत्यस्ति एवं रूपेण अनेकानि लक्षणानि भवन्ति यतः पश्यन्तु शक्तिर्नास्ति असति शक्तं किमपि पदमस्ति वा असति शक्तं पदं नास्ति भवता प्रष्टव्यं शशशृङ्गम् इति पदमस्ति इति न शशशृङ्गम् इति एकं पदं न अस्माभिः किं क्रियते असतः निर्देशः कर्तव्यश्चेत् लोके परस्परं घटयितुम् अशक्यं किमपि पदार्थद्वयं स्वीकृत्य किमपि निर्दिश्यते इदमेव क्रियते शशशृङ्गं वन्ध्या पुत्रः आकाशकुसुमम् असम्बद्धं किमपि असम्बद्धार्थकपदद्वयं घटयित्वा किमपि निर्दिश्यते एतावदेव इदं पदद्वयं शशशृङ्गम् इति तत्र शक्तद्वयमस्ति एवं किल नैयायिकरीत्या वाक्यं तत् शशशृङ्गं वन्ध्यासुतः अन्ततो गत्वा असत् इति शब्दोऽपि न एकः शब्दः यद्यपि सुबन्तम् एकं परन्तु तत्र शक्तद्वयमस्ति असत् न सत् असत् इत्यर्थः यौगिकः शब्दः सः एवञ्च अवयवद्वयं घटयित्वा एव वक्तुं शक्यते अन्यथा असति निरूढः कश्चन शब्दः एवं नास्ति तथा नास्त्येव एवञ्च यौगिकाः शब्दाः निर्मीयन्ते असतः निर्देशाय किमर्थम् इत्युक्ते एकं पदं नास्ति तस्य किञ्चित् द्वयं घटयित्वा एकं पदं निर्माय असत् असत् इति निर्देशः क्रियते इत्येव स्थितिः अतः असति शक्तं किमपि पदं नास्ति यौगिकानि पदानि तु यदा गृह्यन्ते तत्र शक्तद्वयमस्ति इति अवधेयम् एवञ्च एतादृशानि असत्त्वस्वरूपाणि शास्त्रे
अद्वैतशास्त्रे विचार्यन्ते। एतावता अत्र अयं विचारः पर्याप्तः। अत्र अद्य समयः एतेनैव गतः इति चिन्तयामि। गतः नाम पूर्णतया गतः इति न, बहु दूरं गतः। मया अद्य इदं प्रकरणं समापनीयमिति चिन्तितं, पश्यामः। एतावता तु असत्त्वं नाम किं, लक्षणे प्रवेशनीयम् असत्त्वं नाम किं, सत्त्वं नाम किम् इति निर्वचनं सनिष्कर्षं कृतमस्ति उक्तम्। यतः इदम् अवश्यं ज्ञातव्यं, लक्षणस्वरूपम् अन्यथा अवगन्तुं न शक्यते। एवञ्च एवं लक्षणे स्थिते अस्माकं मिथ्यात्वलक्षणं प्रथमलक्षणं कथं पर्यवसितं, कालावच्छिन्न सत्त्वात्यन्ताभाववत् कालावच्छिन्न अबाध्यत्वरूप सत्त्वात्यन्ताभाववत्वे सति, एवं खलु, कालानवच्छिन्नम् अबाध्यत्वं सत्त्वं, तादृश सत्त्वात्यन्ताभाववत्वे सति सत्तादात्म्यशून्यत्वरूपं यद् असत्त्वं तादृश असत्त्वात्यन्ताभाववत्वम् इति। सत्त्वात्यन्ताभाववत्वे सति असत्त्वात्यन्ताभाववत्वं, कालानवच्छिन्न अबाध्यत्वाभावे सति सत्तादात्म्यशून्यत्वाभावः इति अभावद्वयं मेलयित्वा सदसद्विलक्षणत्वम् इत्यस्य अर्थः निरूपितः। अत्र एवं यदा असत्त्वं सत्त्वं च परिष्कृत्य साध्यस्वरूपे निवेश्यते तर्हि भवदुक्तरीत्या व्याघातो वा किमपि न भवति, साध्याप्रसिद्धिरपि न भवति, दृष्टान्ते साध्यवैकल्यं नास्ति, इदं च स्वरूपं दृष्टान्ते समन्वेति, तस्मात् भवदुक्ताः दोषाः न भवन्ति इति एतावता ग्रन्थस्य आशयः जातः। इतः परम् एकः दोषः परिहर्तव्यः, यच्च निर्धर्मकस्य ब्रह्मणः सत्वराहित्येपि सद्रूपत्ववत् प्रपञ्चस्य सद्रूपत्वेन अमिथ्यात्वोपपत्त्या अर्थान्तरम् उक्तं तन्न इति खण्डनं क्रियते। प्रश्नः कः कृतः इति पुनः स्मर्तव्यं। प्रश्नः कृतः, भवता सत्त्वात्यन्ताभावः साध्यते प्रपञ्चे, तावता प्रपञ्चस्य मिथ्यात्वं सिद्ध्यति इति न आलोचनीयं, यतोहि ब्रह्मण्यपि सत्त्वरूपधर्मः नास्ति निर्धर्मकत्वात्। तथापि ब्रह्म स्वयं सद्रूपम् इति कृत्वा ब्रह्मणः अमिथ्यात्वं यथा भवता उच्यते तथा मयापि वक्तुं शक्यते। प्रपञ्चस्य सद्रूपत्वेन अमिथ्यात्वं भवतु इत्युक्ते मिथ्यात्वं मा सिद्ध्यतु इति अर्थान्तरदोषः प्रष्टुं शक्यते किल मया इति चेत् तत्र उच्यते एवं न। एकेनैव सर्वानुगतेन सर्वत्र सत्प्रतीत्युपपत्तौ ब्रह्मवत् प्रपञ्चस्य प्रत्येकं सत्स्वरूपताकल्पने मानाभावात् अनुगत व्यवहार अभाव प्रसंगाच्च इति दूषणद्वयम्। किमुक्तं, प्रपञ्चे सद्रूपत्वं न अङ्गीक्रियते, ब्रह्मणः यथा सद्रूपत्वम् उक्तं तद्वत् प्रपञ्चस्य सद्रूपत्वकल्पने किमपि प्रमाणं नास्ति इति वदामः। कथम् एवं वक्तुं शक्यते इत्युक्ते सामान्यतः मया वक्तुं शक्यते, कोऽपि श्रम एव नास्ति तस्य। किं गौरवं तावदेव, गौरववशादेव प्रपञ्चे प्रत्येकं सद्रूपत्वं न कल्प्यते। ब्रह्मणि सद्रूपत्वकल्पने गौरवं नास्ति। प्रथमतः श्रुतिरस्ति, ब्रह्मणः सद्रूपत्वं वक्तुं श्रुतिरस्ति। सदेव सौम्येदमग्र आसीत् इति श्रुतिः, सत्यं ज्ञानम् अनन्तं ब्रह्म इति श्रुतिः। एवञ्च सर्वत्र सत्यशब्देन सच्छब्देन वा ब्रह्म श्रुत्या निर्दिश्यते। तेनैव अस्माभिः निर्णेतुं शक्यते इदं सद्रूपं, स्वयमेव सद्रूपम् इति निर्णेतुं शक्यते। प्रपञ्चः सद्रूपः,
इति तु श्रुत्या नोक्तम्। प्रत्यक्षेण दृश्यते प्रपञ्चः सद्रूपः इति। प्रत्यक्षेणापि प्रपञ्चः सद्रूपः इति न दृश्यते। प्रपञ्चः सत्त्वेन प्रतीयते तावदेव। प्रपञ्चः सत्त्वेन कथं प्रतीयते इति विचार्यमाणे किं स्वयं सद्रूपत्वात् प्रतीयते वा अथवा सत्त्वम् इति कश्चन धर्मः तत्र अस्ति इति कृत्वा प्रतीयते वा अथवा अन्यत्र विद्यमानेन सत्त्वेन प्रपञ्चः सद्रूपेण प्रतीयते वा इत्येतत् सर्वं परीक्ष्य निर्णेतव्यम् इति स्थितिरस्ति। तस्यां स्थितौ अकस्मात् प्रपञ्चः सद्रूपः इति न वक्तुं शक्यते। कुतः परीक्ष्य यदा निर्णेतव्यं तदानीं गौरवलाघवादिकं द्रष्टव्यं। प्रपञ्चः स्वयं सद्रूपः अत एव सत्त्वेन प्रतीयते इति यदि भवता कल्प्यते तर्हि महद् गौरवम् आपतति। कुतः को नाम प्रपञ्चः? प्रपञ्चः इति कश्चन एकः पदार्थः अस्ति वा? नास्ति। घटपटादि सकल पदार्थ समुदायः खलु प्रपञ्चो नाम। तर्हि प्रपञ्चः सद्रूपः इत्यस्य कः अर्थः उक्तो भवति? प्रत्येकं घटपटादयः सद्रूपाः इति कल्पितं भवति भवता। तर्हि अनंत सद्रूपत्वं कल्पनीयम्। ब्रह्मण सद्रूपत्व कल्पने अयं क्लेशो नास्ति। ब्रह्मणः एकत्वेन भवता मया च अङ्गीकृतत्वात् तस्मात् ब्रह्मणः एकस्य प्रपञ्च सम्बन्धोऽपि क्लुप्तः खलु। एकं यद् ब्रह्म तत् प्रपञ्च सम्बद्धं न वा? सम्बद्धं। किम् एकेन केनचित् पदार्थेन सम्बद्धं वा? न, सर्वेण पदार्थेन सम्बद्धम् इति भवतापि स्वीक्रियते मयापि स्वीक्रियते। मया उच्यमानः सम्बन्धः अन्यो भवतु, तद् आरोपित तादात्म्यं वा किमपि स्यात्, तत्सर्वम् अहम् इदानीं न वदिष्यामि। यतः तत्तु मिथ्यात्व सिद्धि अनन्तरं वक्तव्यं। तदिदानीं नोद्घाटयिष्यामि। किमपि भवतु, ब्रह्मणा सह सर्वस्यापि प्रापञ्चिक पदार्थस्य कश्चित् सम्बन्धः अस्ति न वा? अस्ति। भवतापि अङ्गीक्रियते मयापि अङ्गीक्रियते। भवांस्तु सत्यत्ववादी, प्रपञ्च सत्यत्ववादी। ब्रह्मणः प्रपञ्चस्य च आध्यासिक तादात्म्य सम्बन्धं न स्वीकरोति। मास्तु नाम कञ्चित् सम्बन्धं स्वीकरोति न वा? अवश्यं स्वीकरोति इति वक्तव्यं। तर्हि ब्रह्म सद्रूपम् इति स्वीकरोति वा? तदपि स्वीकरोति इति वक्तव्यं। तर्हि सद्रूपेण ब्रह्मणा सम्बद्धत्वं सर्वस्यापि प्रपञ्चस्य भवान् अङ्गीकरोति। तर्हि तादृश सद्रूप ब्रह्म सम्बद्धत्वादेव सर्वोऽपि प्रपञ्चः सद्रूपेण भासते इति कथने महद् लाघवमस्ति खलु। इदं लाघवं किमर्थं न पर्यालोचयसि? मयापि तदेव पर्यालोच्यते। एवञ्च अनुमिति सिद्धेः पूर्वं यदा लाघवतर्कः अवतरति तदा अनुमितौ अपि तथैव भवति। एवं खलु। परामर्शकाले सिद्ध्यतो धर्मस्य नित्यत्वे एकत्वे च लाघवम् इति न्यायेन खलु जातिसिद्ध्यति इति नैयायिकाः वदन्ति। परामर्शकाले अनुमितेः पूर्वं परामर्शकाले यदा लाघवानुसन्धानं भवति तदा लाघवानुसारेणैव साध्यं सिद्ध्यति इति स्थितिः। एवञ्च इदानीमपि अनुमितिर्न जाता। मास्तु, मिथ्यात्वानुमितेः पूर्वावस्थायामेव वयं विचारं कुर्मः। तस्याम् अवस्थायाम् इदं लाघवं पर्यालोचयतु भवान्। तर्हि भवता इदं निर्णेतुं शक्यते, प्रत्येकं घटपटादि पदार्थेषु सद्रूपत्वं नैव कल्पनीयम्। एकेनैव सद्रूपेण ब्रह्मणा एकेनैव सर्वानुगतेन ब्रह्मणा ब्रह्मगतेन सद्रूपेण ब्रह्मसत्त्वेन सर्वत्र सत्प्रतीत्युपपत्तौ सर्वत्र सन् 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 इति प्रतीतेरुपपत्तौ ब्रह्मवत् प्रपञ्चस्यापि प्रत्येकं सत्स्वभावता कल्पने मानाभावात्। प्रत्येकं प्रपञ्चे एकैकोऽपि पदार्थः सद्रूपः इति कल्पने महदिदं गौरवम् आपतिष्यति। तत्र मानं नास्ति। इदमपि वक्तुं शक्यते, यदा मिथ्यात्वानुमितिर्न सिद्धा चेदपि यद्यनेन अनुमानेन मिथ्यात्वं सिद्ध्येत् तर्हि सद्रूपे ब्रह्मणि अध्यस्तत्वेनैव सर्वोऽपि प्रपञ्चः निरूपयितुं शक्यते इत्यस्यां स्थितौ अधिष्ठानगतेन सत्त्वेनैव आधेयस्य आधेयमिति न वक्तव्यम्, आरोप्यस्यापि
सत्त्वप्रकारकप्रतीत्युपपत्तौ आरोप्ये पृथक् सत्त्वं न कल्पनीयम् इति न्यायः वर्तते। एवञ्च अनेन अनुमानेन मिथ्यात्वं न सिद्धं चेदपि सिद्धेः पूर्वमेव अयं लाघवतर्कः अनुसन्धातुं शक्यते। मिथ्यात्वम् इतः परमेव सिद्ध्यति भवतु नाम, तथापि मिथ्यात्वसिद्धेः पूर्वमेव अयं लाघवतर्कः अनुसन्धीयताम्। तर्हि किं ज्ञायते? ब्रह्मणोऽपि न ब्रह्मणः यथा सत्त्वं तथा सद्रूपत्वं तथा प्रपञ्चेऽपि सद्रूपत्वं कल्पनीयमिति नास्ति। तस्मात् एतावता किं जातम्? अर्थान्तरदोषो वारितः। कथम् इत्युक्ते प्रपञ्चस्यापि सद्रूपत्वाङ्गीकारेण अमिथ्यात्वं मयाप्युपपादयितुं शक्यते इति यद्भवता उच्यते तत्तु न शक्यते इति व्याख्यातम्। अनुगत व्यवहाराभाव प्रसंगाच्च इति द्वितीयो दोषः। कुत्र दोषः इत्युक्ते प्रपञ्चे विद्यमानः एकैकोऽपि पदार्थः सद्रूपः इति कल्प्यते यदि, तर्हि घटस्य सद्रूपत्वं पटे नास्ति, पटस्य सद्रूपत्वं घटे नास्ति इति कृत्वा सर्वानुगतम् एकं सत्त्वं नास्ति। तर्हि सर्वानुगतम् एकं सत्त्वं नास्ति चेत् सर्वानुगता एकरूपा प्रतीतिः नैव उपपादयितुं शक्यते। सर्वानुगता एकरूपा प्रतीतिः उपपादनीया इति कृत्वा खलु नैयायिकैः एका सत्ताजातिः कल्प्यते। परन्तु तस्यापि पराजयो जातः वस्तुगत्या। सत्ताजातिं प्रकल्प्यापि सा सत्ताजातिः तेन त्रिषु पदार्थेष्वेव अङ्गीकृता, अन्यत्र नास्ति। तर्हि अन्येषु पदार्थेषु कथं सत्त्वप्रकारकप्रतीतिः इति तेन वक्तव्यं। समवायः सन् अभावः सन् इत्यादि प्रतीतिः कथम् इति पृष्टे यद्यपि समवायसम्बन्धेन नास्ति तथापि अन्येन सम्बन्धेन भवति इति तेन कथञ्चित् उपपादनं क्रियते। तदपि दूषणीयमेव। तद् दूषणं पश्चात् वक्ष्यते, इदानीं मास्तु। मया किमर्थम् उक्तम् एतावत्पर्यन्तं? सर्वानुगतप्रतीतिः सर्वानुगतेन एकेन पदार्थेन निर्वोढव्या इति शास्त्रेषु मर्यादा अस्ति। तां मर्यादाम् आलोच्यैव जातिं साधयन्ति शास्त्रकाराः। तर्हि अत्रापि इदम् अनुसन्धेयं। सर्वानुगता सत् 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 इति प्रतीतिः निर्वोढव्या चेत् तदर्थं सर्वानुगतम् एकं सत्त्वं स्वीकर्तव्यम्। तस्मात् प्रत्येकं सद्रूपता कल्पने अनुगतप्रतीतिः व्यवहारो वा न स्यात् इति दोषः। एवञ्च भवता पृष्टाः सर्वेपि दोषाः वारिताः। अतः सत्त्वात्यन्ताभाव असत्त्वात्यन्ताभावरूप धर्मद्वयवत्वं मिथ्यात्वम् इति लक्षणं युक्तमेव इति जातम्। यदा इदं युक्तं भवति तदा तृतीयलक्षणमपि तृतीयपरिष्कारोऽपि तुल्यरीत्या योजनीयं तावदेव। तत्र केवलम् एकविशिष्टम् अपरम् इति कृतं तावदेव। सत्त्वात्यन्ताभाव विशिष्ट असत्त्वात्यन्ताभाववत्वम् इत्येको धर्मः तृतीयविकल्पे। द्वितीयविकल्पे तु धर्मद्वयम् इति पृथक् कृतम्। उभयत्वेन रूपेण साध्यं। द्वितीयविकल्पपक्षे उभयत्वेन रूपेण साध्यं निर्देष्टव्यं। तृतीयविकल्पपक्षे तथा नास्ति, तावानेव भेदः। एवञ्च द्वितीयपक्षः साधितश्चेत् तृतीयपक्षोऽपि साधित एव। इतः परं सत् प्रतियोगिक असत् प्रतियोगिक भेदद्वयं वा साध्यम् इति इदमेव वस्तुगत्या विवक्षितम्। पश्यन्तु, सदसद्विलक्षणत्वम् इति खलु मूलवाक्यं। सदसद्विलक्षणत्वं मिथ्यात्वं। सदसद्विलक्षणत्वं नाम किं? विलक्षणत्वम् इति शब्दः भेदपरः न तु अत्यन्ताभावपरः। विलक्षणत्वं नाम एतद् विलक्षणम् इदम्, एतद् भिन्नम् इत्यर्थः। घटः पटाद् विलक्षणः इत्युक्ते घटः पटात् भिन्नः इत्यर्थः। एवञ्च विलक्षणम् इति शब्देन अन्योन्याभावः उच्यते, न तु अत्यन्ताभावः। एवं स्थिते सदसद्विलक्षणत्वम् इति शब्दात् साक्षात् कः अर्थः लभ्यते? सद्विलक्षणत्वे सति असद्विलक्षणत्वम् इति। तस्य कोऽर्थः? सद्भिन्नत्वे सति असद्भिन्नत्वम् इति। एवञ्च भेदघटितं लक्षणं वक्तुं युक्तं, न तु अत्यन्ताभावघटितम्। एतावत्पर्यन्तम् अस्माभिः अत्यन्ताभावघटितं लक्षणमुक्तम्।
सत्त्वात्यन्ताभाववत्वे सति असत्त्वात्यन्ताभाववत्वम् इति। अर्थस्तु समानः, परन्तु सद्भिन्नत्वे सति असद्भिन्नत्वम् इति लक्षणम् उचिततरम् इति तु अवश्यं वक्तव्यम्। कथम् इत्युक्ते अस्मिन् पक्षे पूर्ववत् दोषस्य आपादनमेव कर्तुं न शक्यते इति। कथम् इति पश्यतु। इदानीं सत्त्वात्यन्ताभाववत्वं सद्भिन्नत्वम् अनयोः कः भेदः? स्वरूपे कः भेदः? स्वरूपे भेदः इत्युक्ते एकत्र अत्यन्ताभावः प्रविष्टः, अन्यत्र अन्योन्याभावः इति। तेन फले कः भेदः इति चेत् पश्यन्तु, इदं पुरतः मम पुरतः पुस्तकमस्ति। अत्र घटत्वात्यन्ताभावः अस्ति, घटभिन्नत्वमस्ति। एक एव अर्थः। घटत्वात्यन्ताभावः अस्ति चेत् अवश्यं घटभिन्नत्वमस्ति, एवं खलु? तद्वदेव जातं। सत्त्वात्यन्ताभावः अस्ति इत्युक्ते सद्भिन्नत्वमस्ति, एक एव अर्थः इति चेत् तथा न, किञ्चित् पर्यवसानं भिन्नं। सद्भिन्नत्वं यदि उच्यते तर्हि पूर्ववत् दोष एव प्रष्टुं न शक्यते। पूर्वम् अर्थान्तरदोषः पृष्टः खलु। ब्रह्मणि सत्त्वं मास्तु तथापि ब्रह्म सद्रूपमस्तु इति भवता पृष्टं। परन्तु ब्रह्म सद्भिन्नम् इत्युक्ते सद्रूपमस्तु, क्षम्यतां मया अन्यथा उच्यते, प्रपञ्चे सद्रूपत्वं मास्तु, सत्त्वरूपधर्मो मास्तु तथापि सद्रूपत्वमस्तु इति पृष्टं। ब्रह्मणि न, प्रपञ्चे खलु प्रष्टव्यं। प्रपञ्चे सद्रूपत्वं मास्तु, सद्रूपत्वं मास्तु इति न, सत्त्वरूपधर्मो मास्तु तथापि सद्रूपत्वमस्तु इति तेन पृष्टं। तथा इदानीं प्रष्टुं न शक्यते। प्रपञ्चः सद्भिन्नः इति यदा साध्यते तर्हि प्रपञ्चः सद्रूपः अस्तु इति भवता प्रष्टुमेव न शक्यते इति। कथम् इति वदामि। अस्मिन् पुस्तके पुस्तकं नास्ति, पुस्तके पुस्तकं नास्ति इत्युक्तेपि पुस्तकरूपत्वं प्रष्टुं शक्यते। इदं पुस्तकरूपं भवति, परन्तु पुस्तकभिन्नम् इत्युक्ते पुस्तकरूपत्वं भवतु इति प्रष्टुं न शक्यते। सत्त्वम् इति कश्चन धर्मः ब्रह्मणि नास्ति, तथापि सत्त्वम् इति कश्चन धर्मः प्रपञ्चे नास्ति, तथापि प्रपञ्चः सद्रूपः भवितुमर्हति इति ब्रह्मणि दृष्टम्। ब्रह्मणि सत्त्वम् इति कश्चन धर्मो नास्ति इत्युच्यते, नाम पारमार्थिकधर्मो नास्ति इति। व्यावहारिकं तु भवति। पारमार्थिकं सत्त्वं नास्ति खलु ब्रह्मणि। पारमार्थिकं सत्त्वं नास्ति चेदपि सद्रूपम् इति भवता उच्यते खलु। तद्वत् मयापि उच्यते इति। परन्तु प्रपञ्चः सद्भिन्नः इति यदा उच्यते तर्हि सद्भिन्नत्वेपि सद्रूपत्वं भवतु इति प्रष्टुं न शक्यते। अतः सद्भिन्नत्वे सति असद्भिन्नत्वम् इत्यस्तु। इदमेव सदसद्विलक्षणत्वम् इत्युच्यमाने। सदसद्विलक्षणत्वम् इति शब्दस्य यथा श्रुत एव अर्थः गृहीतो भवति इत्येको विशेषः, अपरश्च अर्थान्तररूपदोषः प्रष्टुमपि न शक्यते इति अपरो विशेषः। तस्मात् वस्तुगत्या मूलकारेण विवक्षितं लक्षणम् अत्यन्ताभावघटितं न, किन्तु भेदघटितमेव। अत्यन्ताभावघटितम् उच्यते चेदपि दोषस्तु वारयितुं शक्यते इति कृत्वा तथा व्याख्यातम्। भवता पृष्टास्तु दोषाः वारयितुं शक्यन्ते इति कृत्वा तथा उक्तम्। वस्तुतस्तु तन्न विवक्षितम् इति इदानीम् उच्यते। सत्प्रतियोगिक असत्प्रतियोगिक भेदद्वयं वा साध्यं, तथा च उभयात्मकत्वे अन्यतरात्मकत्वे वा तादृशभेदासंभवेनैव ताभ्याम् अर्थान्तर अनवकाशः। अर्थान्तरं भवति इति चोद्यस्य इदानीम् अवकाश एव नास्ति इति विशेषः। कथं पश्यतु। उभयात्मकत्वे अन्यतरात्मकत्वे वा इति। प्रपञ्चः उभयात्मकः इति कश्चन पक्षः। उभयात्मको नाम सदसदात्मकः इति कश्चन पक्षः। प्रपञ्चः सदसद्रूपः। कस्यचित् वादिनः तथा पक्षः स्यात्। कश्चित् सद्रूपः इति वदति, कश्चित् असद्रूपः इति वदति। प्रपञ्चः सद्रूपः इति कः वदति? माध्वः वदति। प्रपञ्चः सद्रूपः।
इति माध्वो वदति। प्रपञ्चः असद्रूपः इति वदति कः? बौद्धः शून्यवादी असद्रूपः इति वदति। एवमेव प्रपञ्चः सदसद्रूपः इति कश्चन वदेत्। कः तथा वदेत् इत्युक्ते यद्यपि तथाविधाः वादिनः न तथा प्रसिद्धाः, परन्तु ब्रह्मानन्दीय व्याख्याने उक्तं कथञ्चित् तत् योजनीयं, योजयितुं शक्यते। वाचस्पतिमिश्र कृत न्यायवार्तिकतात्पर्यटीकानुसारेण किञ्चित् कल्पनं कृतमस्ति। प्रपञ्चस्य असद्रूप आरोपित धर्म संसर्ग विशिष्टरूपेण असत्वं स्वरूपेण च सत्वम् इत्येवं प्रपञ्चस्य सदसद्रूपत्वं वक्तव्यम् इत्येवं किमपि योजितं। तदिदानीं मास्तु युष्माकं। तत्र तादृशं योजनं स्वीकृत्य प्रपञ्चः सदसद्रूपः इति कथयन्तः केचन दार्शनिकाः भवेयुः। तेषां मतेपि अर्थान्तरं न भवति। यतः सदसद्रूपत्वं भवता इदानीम् आपादयितुं न शक्यते, यतः मया सद्भिन्नत्वं साध्यते, सदसद्भिन्नत्वं साध्यते। एवञ्च सदसद्भिन्नस्य सदसद्रूपत्वं न सम्भवति। पुस्तकभिन्नस्य पुस्तकरूपत्वं भवति वा? घटभिन्नस्य घटरूपत्वं भवति वा? न भवति। तस्मात् सदसद्भिन्नत्वं यदा मया साध्यते हेतुना, तर्हि सदसद्भिन्नत्वम् अस्तु, तथापि सदसद्रूपत्वम् अस्तु इति भवता प्रष्टुं न शक्यते। एवमेव सद्भिन्नत्वं यदा साध्यते तदा सद्रूपत्वम् अस्तु इति माध्वेन प्रष्टुं न शक्यते। असद्भिन्नत्वं यदा साध्यते तदा असद्रूपत्वम् अस्तु इति शून्यवादिना प्रष्टुं न शक्यते। तस्मात् सदसद्भिन्नत्वं मिथ्यात्वम् इति यदा साध्यं निर्दिश्यते तदा एतैः वादिभिः कैश्चिदपि अर्थान्तरदोषस्य आपादनमेव कर्तुं न शक्यते इति। अयं विषयः समाप्तः। न च असत्त्वव्यतिरेकांशस्य असद्भेदस्य च प्रपञ्चे सिद्धत्वेन अंशतः सिद्धसाधनम् इति वाच्यम्। गुणादिकं गुण्यादिना भिन्ना भिन्नं समानाधिकृतत्वादिति भेदाभेदवादि प्रयोगे तार्किकाद्यङ्गीकृतस्य भिन्नत्वस्य सिद्धावपि उद्देश्य प्रतीत्यसिद्धेः यथा न सिद्धसाधनं तथा प्रकृतेपि मिलित प्रतीतेरुद्देश्यत्वात् न सिद्धसाधनम्। तत्र अयम् अत्यन्त सरलः विषयः। किमपि नास्ति। अंशतः सिद्धसाधनम् इत्येकः दोषः भवति इति पृच्छति। अंशतः सिद्धसाधनं नाम साध्ये एकांशस्य सिद्धौ सिद्धसाधनम् इति। कथं? विमतं सदसद्भिन्नम् इति अस्माभिः अनुमानप्रयोगः क्रियते। तदा नैयायिको वदति सदसद्भिन्नम् इति भवता साध्ये अंशद्वयं प्रवेशितं, सद्भिन्नत्वम् असद्भिन्नत्वं च, तत्र प्रपञ्चे असद्भिन्नत्वं मम सिद्धम् इति नैयायिकः वदति। शून्यवादी वदति सद्भिन्नत्वं मम सिद्धम् इति, यतः सः असद्रूपत्वं स्वीकरोति। एवञ्च साध्यस्य एकांशः मम सिद्धः, तस्मात् अंशतः सिद्धसाधनं भवति इति प्रश्नः उत्थापितः। तस्य समाधानं किमुच्यते? एवं दोषः न प्रष्टव्यः भोः। मया मिलितं साध्यते किल, मिलितं यदा साध्यते तदा उभयत्वेन रूपेण साध्यं विवक्षितम्। सद्भिन्नत्व असद्भिन्नत्व एतदुभयम् उभयत्वेन रूपेण यदा उभयत्वं यदा साध्यतावच्छेदकं भवति तदा एकांशसिद्धः इति कृत्वा सिद्धसाधनं भवता प्रष्टुं न शक्यते इति समाधानं तावदेव। न च असत्त्वव्यतिरेकांशस्य असद्भेदस्य च प्रपञ्चे सिद्धत्वेन इत्युक्ते असद्भिन्नत्वं प्रपञ्चे सिद्धं खलु माध्वस्य। माध्वः प्रपञ्चः असन् इति न वदति। तर्हि सद्भिन्नत्वमेव तस्य नूतनम्, असद्भिन्नत्वं नूतनं नास्ति। असद्भिन्नत्वं सोऽप्यङ्गीकरोति। तर्हि असद्भिन्नत्वं मम सिद्धम् इति कृत्वा सिद्धसाधनं भवान् न प्रष्टुमर्हति। न च असत्त्वव्यतिरेकांशस्य असद्भेदस्य च प्रपञ्चे सिद्धत्वेन अंशतः सिद्धसाधनमिति वाच्यं न च वाच्यं। कुतः? एकम् उदाहरणं प्रयच्छति तत्र। गुणादिकं गुण्यादिना भिन्ना भिन्नं समानाधिकृतत्वात् इति भेदाभेदवादि प्रयोगे
तार्किकाद्यङ्गीकृतस्य भिन्नत्वस्य सिद्धावपि उद्देश्य प्रतीत्यसिद्धेः यथा न सिद्धसाधनं तथा प्रकृतेऽपि मिलितप्रतीतेरुद्देश्यत्वात् न सिद्धसाधनं। पश्यतु, मिलितप्रतीतेरुद्देश्यत्वात्। मिलितप्रतीतिः नाम उभयत्वेन रूपेण साध्यसिद्धिः, सा एव अत्र उद्दिष्टा वर्तते। सा यावत्पर्यन्तं तव न सिद्ध्यति तावत्पर्यन्तं सिद्धसाधनं मम सिद्धमेव इदम् अंशतः सिद्धम् इत्यादिकं प्रष्टुं न शक्यते इति। तत्र उदाहरणं गुणादिकं गुण्यादिना भिन्ना भिन्नं समानाधिकृतत्वात् इति भेदाभेदवादिनाम् एकः प्रयोगः, अनुमानप्रयोगः। तत्र भेदाभेदवादः इत्यस्ति। इदम् उदाहरणार्थं प्रकृते लिखितं तावदेव। मीमांसकः नैयायिकं प्रति अनुमानं करोति गुणगुणिनोः भेदाभेदं साधयितुं। नैयायिकः गुणगुणिनोः कं सम्बन्धम् अङ्गीकरोति? समवाय सम्बन्धम् अङ्गीकरोति। गुणगुणिनोः समवायः। मीमांसकः भेदाभेदम् अङ्गीकरोति। तर्हि मीमांसकः नैयायिकं प्रति भेदाभेदं साधयितुम् अनुमानं करोति गुणादिकं गुण्यादिना भिन्ना भिन्नम् इति। इत्युक्ते गुणः गुणिप्रतियोगिक भेदाभेद उभयवत् इति अनुमानप्रयोगं करोति इत्यर्थः। गुणः वा गुणी वा एकः पक्षी कर्तव्यः। गुणः गुणिसकाशात् भिन्नः अभिन्नश्च इति अनुमानप्रयोगं करोति। गुणः गुणिसकाशात् भिन्नः अभिन्नश्च इति। समानाधिकृतत्वात् इति हेतुः। हेतुः कोऽपि भवतु, तत्र इदानीं विचारो नास्ति। अत्र अपेक्षितांशः कः इत्युक्ते गुणः गुणिना सह भिन्नः अभिन्नश्च इति खलु साध्यते। भिन्नाभिन्नम् इति साध्यनिर्देशः क्रियते। कः? मीमांसकः नैयायिकं प्रति। इदानीं नैयायिकस्य तु भेदसिद्ध एव, अभेदः खलु नूतनः। गुणगुणिनोः भेदमेव सः अङ्गीकरोति, न तु अभेदम्। मीमांसकस्तु किम् अङ्गीकरोति? भेदाभेदम् अङ्गीकरोति। तर्हि नैयायिकः भेदाभेदं न अङ्गीकरोति यद्यपि, परन्तु भेदम् अङ्गीकरोति। तर्हि भिन्नाभिन्नम् इत्यस्मिन् साध्ये एकदेशः भेदः, स तु सिद्धः खलु नैयायिकस्य इति कृत्वा अत्रापि अंशतः सिद्धसाधनम् इति दोषः स्यात्। अस्मिन् अनुमाने अंशतः सिद्धसाधनम् इति दोषः स्यात्। परन्तु इदम् अनुमानं नैयायिकेन यदा खण्डितं तदानीम् अन्य एव कश्चन दोषः उक्तः। अंशतः सिद्धसाधनं भवति इति नोक्तं। किमर्थं? सः दोषः अत्र न वक्तुं शक्यते इति नैयायिकः जानाति। एवञ्च इदं मीमांसकेन नैयायिकं प्रति प्रयुज्यमानम् अनुमानम् अस्मिन् अनुमाने इदम् अनुमानं नैयायिकाः खण्डयन्ति। परन्तु खण्डनकाले तर्हि तैः अंशतः सिद्धसाधनं भवति इति दोषः उक्तो वा इत्युक्ते नोक्तः, मणिकारेण नोक्तः इति। मणिकारः इदं तत्त्वचिन्तामणिकारः इदम् अनुमानं खण्डयति, परन्तु अंशतः सिद्धसाधनं भवति इति दोषं न उद्भावयति। किमर्थं नोद्भावयति इत्युक्ते यदा भिन्नाभिन्नम् इति साध्यनिर्देशः क्रियते तर्हि अंशतः सिद्धसाधनं न प्रष्टव्यं। तस्मात् इति भेदाभेदवादि प्रयोगे तार्किकाद्यङ्गीकृतस्य भिन्नत्वस्य सिद्धावपि उद्देश्य प्रतीत्यसिद्धेः यथा न सिद्धसाधनं तथा प्रकृतेऽपि मिलितप्रतीतेरुद्देश्यत्वात् न सिद्धसाधनं। यथा तत्त्वाभेदे घटः कुम्भः इति सामानाधिकरण्यप्रतीतेरदर्शनेन मिलितप्रतीतिरुद्देश्या तथा प्रकृतेऽपि सत्वरहिते तुच्छे दृश्यत्वादर्शनेन मिलितस्य तत्प्रयोजकतया मिलितसिद्धिरुद्देश्या इति समानम्। अतएव सत्वात्यन्ताभाववत्वे सति असत्वात्यन्ताभावरूपं विशिष्टं साध्यम् इत्यपि साधु इति पर्यन्तं समापयति। किमुक्तम्? इदमुक्त्वा अद्य समापयामि। इदं प्रकरणम् अद्य न समाप्यते इति भाति। इतोपि एकः अंशः वक्तव्यः अस्ति। पश्यन्तु, अस्मिन् अनुमाने गुणादिकं गुण्यादिना भिन्ना भिन्नं समानाधिकृतत्वात् इति हेतुः प्रयुक्तः। समानाधिकृतत्वात्, तत्र समानाधिकृतत्वं नाम हेतुः। हेतोः कः अर्थः? सामानाधिकरण्यप्रतीतिविषयत्वात् इति।
सामानाधिकरण्येन प्रतीयते। यत् सामानाधिकरण्येन प्रतीयते तत्र भेदाभेदो वक्तव्यः इति मीमांसकानाम् आशयः। कोऽर्थः? सामानाधिकरण्येन प्रतीयते इत्युक्ते समानाधिकरणशब्देन निर्दिश्यते इत्यर्थः। समानाधिकरणेन शब्देन निर्दिश्यते। समानाधिकरणेन शब्देन इत्युक्ते कोऽर्थः? एकविभक्त्यन्तेन शब्देन निर्दिश्यते इति। यथा घटः मृद्घटः इति, नीलो घटः इति। नीलो घटः इति निर्दिश्यते। मृद् घटः इति वत् नीलो घटः इति निर्दिश्यते खलु। तेन ज्ञायते नीलस्य घटस्य च भेदाभेदः इति, गुणस्य गुणिनश्च भेदाभेदः इति सिद्ध्यति इति मीमांसकस्य आशयः। अनेन अभिप्रायेण समानाधिकृतत्वात् इति हेतुः प्रयुक्तः। अस्तु अनेन भेदाभेद कथं सिद्ध्यति इति पृष्टे मीमांसकः किं ब्रूयात्? केवलभेदे सत्यपि समानाधिकरण्येन प्रयोगो नास्ति, केवलाभेदे सत्यपि समानाधिकरण्येन प्रयोगो नास्ति। अतः समानाधिकरण्येन प्रयोगः, शब्दप्रयोगः यत्र भवति तत्र भेदाभेद एव वक्तव्यः इति मीमांसकः उपपादयिष्यति। कथम् इत्युक्ते पश्यतु, केवलभेदः ययोः घटपटयोः तत्र घटः पटः इति समानाधिकरण्येन निर्देशः सम्भवति वा? गौरश्वः इति समानाधिकरण्येन निर्देशो न सम्भवति। कुतः? अत्यन्तभेदः तयोः। अत्यन्त अभेदः ययोः वर्तते तत्रापि समानाधिकरण्येन प्रयोगो न भवति। यथा घटः कलशः इति न भवति। कुतः? घटकलशयोर् अत्यन्त अभेदस्य सत्त्वात्। तर्हि समानाधिकरण्येन निर्देशः कुत्र भवति इत्युक्ते तत्रैव भवति यत्र भेदश्च वर्तते अभेदश्च वर्तते। तस्मात् समानाधिकरण्येन प्रतीतिबलात् अथवा समानाधिकरणशब्दनिर्दिष्टत्वात् निर्देशः यत्र भवति तत्र भेदाभेदः सिद्ध्यति इत्यभिप्रायेण मीमांसकः एवं वदति। तदेव उच्यते यथा तत्त्वाभेदे, तत्त्वाभेदे नाम अत्यन्ताभेदे घटः कुम्भः इति समानाधिकरण्यप्रतीतेरदर्शनेन प्रतीतिः न दृश्यते खलु। घटः कुम्भः इति प्रतीतिर्न दृश्यते इति कृत्वा मिलितप्रतीतिरुद्देश्या। मिलितप्रतीतिरुद्देश्य नाम केवलाभेदे सत्यपि समानाधिकरण्यप्रतीतिर्न भवति, केवलभेदे सत्यपि समानाधिकरण्येन प्रतीतिर्न भवति इति कृत्वा भेद अभेदयोः उभयोः सिद्धावेव समानाधिकरण्येन प्रतीतिर्भवति। अतः मिलितप्रतीतिरेव प्रयोज्या भवति। हेतुसाध्ययोः प्रयोज्यप्रयोजकभावो वक्तव्यः। अयं हेतुः कथं साध्यसिद्धिं प्रयोजयति? समानाधिकृतत्वादिति हेतुः। समानाधिकृतत्वहेतुः कथं साध्यसिद्धिं प्रयोजयति इति वक्तव्यं किल। धूमः वह्निरूपं साध्यं कथं प्रयोजयति इत्युक्ते धूमस्य वह्निजन्यत्वात्। धूमस्य वह्निजन्यत्वादेव। यदि वह्निर्न स्यात् तर्हि धूमोऽपि न स्यात्। कुतः? धूमस्य वह्निजन्यत्वात् इति खलु प्रयोज्यप्रयोजकभावो वक्तव्यः। तद्वत् यदि भेदाभेदौ न स्यातां तर्हि समानाधिकृतत्वं न स्यात्, समानाधिकरण्येन शब्दप्रयोगो न स्यात् इति किल मीमांसकस्य आशयः। तस्मात् समानाधिकरण्येन निर्देशः कीदृशं साध्यं प्रयोजयति? केवलं भेदमपि न प्रयोजयति, केवलम् अभेदमपि न प्रयोजयति, किन्तु भेदाभेदं प्रयोजयति। तस्मात् भेदाभेदरूप साध्यसिद्धिपर्यन्तम् अस्य हेतोः व्यापारः अस्ति। तस्मात् मिलितस्य प्रतीतिं सम्पाद्यैव अयं हेतुः विरमति इति ज्ञायते। तस्मात् मिलितप्रतीतेरुद्देश्यत्वम् अत्र स्फुटं भवति। अस्य अनुमानस्य खण्डनं कथं क्रियते इत्यन्यो विषयः। कथमपि वा खण्डनं क्रियतां, परन्तु यत्र मिलितप्रतीतिर्भवतु इति कृत्वा तादृशं हेतुविशेषं प्रयुङ्क्ते तत्र मिलितप्रतीतिरेव उद्देश्या वक्तव्या। तस्मात् तत्र एकदेशसिद्धः इति कृत्वा सिद्धसाधनतारूपदोषो नास्ति इति आशयः। तथा प्रकृतेऽपि सत्वरहिते तुच्छे दृश्यत्व अदर्शनेन
मिलितस्य तत्प्रयोजकतया मिलितसिद्धिरुद्देश्या इति समानम्। अस्माकं मिथ्यात्वानुमाने हेतुः कः? दृश्यत्वम् इति हेतुः। केवलं तत्र दृश्यत्वं असति भवति वा? सत्वरहिते असति भवति वा? न भवति। यतोहि किमुच्यते? सद्भिन्नत्वमात्रेण दृश्यत्वं न सिद्ध्यति। सद्भिन्नत्वे सति असद्भिन्नत्वम् इति साध्यम् अपेक्षते। केवलं सद्भिन्नत्वमात्रेण दृश्यत्वहेतुः न कृतकृत्यो भवति। कुतः? सद्भिन्नत्वं तुच्छेप्यस्ति। तुच्छे दृश्यत्वमस्ति वा? नास्ति। तर्हि दृश्यत्वरूपः हेतुः किमर्थम् आगतः इत्युक्ते केवलं सद्भिन्नत्वं साधयितुं नागतः, किन्तु असद्भिन्नत्वे सति सद्भिन्नत्वं साधयितुम् आगतः। केवलम् असद्भिन्नत्वं वा केवलं सद्भिन्नत्वं वा साधयितुं दृश्यत्वहेतुर्नागतः, किन्तु दृश्यत्वहेतुः सद्भिन्नत्वे सति असद्भिन्नत्वरूपं साध्यं प्रयोजयति, अथवा सद्भिन्नत्व असद्भिन्नत्वरूप उभयं वा प्रयोजयति इति वक्तव्यम्। इति कृत्वा मिलितप्रतीतिरेव अत्रापि उद्देश्या इति समानम्। अतः अंशतः सिद्धसाधनरूपः दोषः अत्र नास्ति। एवञ्च अयं दोषः यथा सद्भिन्नत्व असद्भिन्नत्वरूप धर्मद्वयं साध्यम् इति इदानीम् उक्ते कल्पे अयं दोषः यथा वारितः तथा अत्यन्ताभावघटिते प्रथमकल्पेपि वारणीय एव। प्रथमकल्पे नाम द्वितीयकल्पे अत्रापि वारणीयमेव। अत एव सत्त्वात्यन्ताभाववत्वे सति असत्त्वात्यन्ताभावरूपं विशिष्टम् इत्यपि साध्यं साधु, तृतीयकल्पोऽपि साधु। एवञ्च एतावता अस्माभिः साध्यस्य चतुर्धा आकारः वक्तुं शक्यते। कथं? सत्त्वात्यन्ताभाव असत्त्वात्यन्ताभावरूप धर्मद्वयवत्वं मिथ्यात्वम्, अथवा सद्भिन्नत्व असद्भिन्नत्वरूप धर्मद्वयवत्वं मिथ्यात्वम्, अथवा सत्त्वात्यन्ताभाव विशिष्ट असत्त्वात्यन्ताभाववत्वं मिथ्यात्वम्, अथवा सद्भिन्नत्व विशिष्ट असद्भिन्नत्वं मिथ्यात्वम् इति चतुर्धा लक्षणम् एतावता निरूपितम् इति अद्य समापयामि। एवमेव श्वः अपि प्रातःकाले 7:30 मिलामः। श्रीगुरुभ्यो नमः। ओं तत्सत्। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।